विश्वजितीक्षितीशम् निःशेषविश्राणितकोशजातम् उपात्तविद्यो गुरुदक्षिणार्थी कौत्सः प्रपेदे परतन्तु शिष्यः तमध्वरे विश्वजितीक्षितीशम् निःशेषविश्राणितकोशजातम् उपात्तविद्यो गुरुदक्षिणार्थी कौत्सः प्रपेदे परतन्तु शिष्यः तमध्वरे विश्वजितीक्षितीशम् निःशेषविश्राणितकोशजातम् उपात्तविद्यो गुरुदक्षिणार्थी कौत्सः प्रपेदे परतन्तु शिष्यः सर्वत्र नो वार्तमवेहि राजन्नाथे कुतस्त्वय्यशुभं प्रजानां सूर्ये तपत्यावरणाय दृष्टेः कल्पेतलोकस्य कथं तमिस्रा सर्वत्र नो वार्तमवेहि राजन्नाथे कुतस्त्वय्यशुभं प्रजानां सूर्ये तपत्यावरणाय दृष्टेः कल्पेतलोकस्य कथं तमिस्रा सर्वत्र नो वार्तमवेहि राजन्नाथे कुतस्त्वय्यशुभं प्रजानां सूर्ये तपत्यावरणाय दृष्टेः कल्पेतलोकस्य कथं तमिस्रा शरीरमात्रेण नरेन्द्रतिष्ठन्नाभासि तीर्थप्रतिपादितर्थिः आरण्यकोपात्तफलप्रसूतिः स्तम्भेन निवारैवावशिष्टः शरीरमात्रेण नरेन्द्रतिष्ठन्नाभासि तीर्थप्रतिपादितर्थिः आरण्यकोपात्तफलप्रसूतिः स्तम्भेन निवारैवावशिष्टः शरीरमात्रेण नरेन्द्रतिष्ठन्नाभासि तीर्थप्रतिपादितर्थिः आरण्यकोपात्तफलप्रसूतिः स्तम्भेन निवारैवावशिष्टः तिरुमञ्जनं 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 इति तिरुमञ्जनं